फंक्शन्स् इन् C and C++ इति विषयकस्य स्पोकन् ट्युटोरियल् प्रति स्वागतम्। अस्मिन् पाठे वयम् इमान् विषयान् ज्ञास्यामः। फंक्शन नाम किम्, फंक्शन इत्यस्य सिंटैक्स, रिटर्न स्टेटमेंट इत्यस्य सार्थकता च। उदाहरणे सह वयमिदं कुर्मः। वयं कांश्चन सामान्यदोषान् तत्परिहारोपायान् च ज्ञास्यामः। पाठस्यास्य ध्वन्यङ्कनायाहम् उबुन्तु ऑपरेटिंग सिस्टम वर्जन 11.10 GCC तथा G++ कंपाइलर वर्जन 4.6.1 च उपयुञ्ज्महे। वयं फंक्शन्स् इत्येतेषां पीठिकया सह प्रारभामहे। फंक्शन इतीदं निर्दिष्टकार्यस्य एक्सिक्यूट करणाय प्रोग्राम युतं भवति। प्रत्येकं प्रोग्राम एकं तदधिकं वा फंक्शन्स् प्राप्नोति। एक्सिक्यूट करणादनन्तरं कंट्रोल इतीदं एक्सेस् स्थानं प्रति आगच्छति। फंक्शन इत्यस्य सिंटैक्स पश्यामः। रिटर्न टाइप इतीदं डेटा इत्यस्य विधं डिफाइन करोति, तत्तु फंक्शन रिटर्न्स् इति। फंक्शन नेम इतीदं डिफाइन करोति। पैरामीटर्स् इत्युक्ते वेरिएबल नेम्स् तथा तेषां विधस्य लिस्ट वर्तते। वयम् एकं एम्प्टी पैरामीटर लिस्ट स्पेसिफाई कर्तुं शक्नुमः। इदं फंक्शन विदाउट आर्गुमेंट्स् इति कथ्यते, अपि चेदं फंक्शन्स् विथ आर्गुमेंट्स् इति कथ्यते। अधुना एकं प्रोग्राम void उपयुज्य कुर्मः। अहम् एडिटर मध्ये प्रोग्राम लिखितवान् अस्मि, अतः तदुद्घाटयामि। स्मरन्तु यत् अस्माकं फाइल नेम फंक्शन इत्यस्ति, अपि च वयं सञ्चिकां .c एक्सटेन्शन् इत्यनेन सह सेव् कुर्मः। अधुना अहं कोड विवृणोमि। इदमस्माकं हेडर फाइल वर्तते। एकस्य फंक्शन इत्यस्य विनियोगात् प्राक् तत् डिफाइन भवितव्यम्। वयमत्र add नाम्नः फंक्शन डिफाइन कृतवन्तः। पश्यन्तु, add फंक्शन इतीदं विना आर्गुमेंट्स् वर्तते, अपि च रिटर्न टाइप इतीदं void वर्तते। द्विप्रकारकाणि फंक्शन्स् वर्तन्ते। यूजर डिफाइन्ड तत्तु अस्माकं add फंक्शन इव, तथा प्रीडिफाइन्ड तत्तु अस्माकं printf तथा मेन फंक्शन इव। वयमत्र a तथा b इतीमे 2 तथा 3 मूल्यत्वेन इनिशियलाइज कृतवन्तः। वयमत्र c इति वेरिएबल डिक्लेयर कृतवन्तः। पश्चात् वयं a तथा b अनयोर् मौल्यं संयोजयामः। फलितं c मध्ये रक्ष्यते। पश्चात् वयं फलितं मुद्रापयामः। इदमस्माकं मेन फंक्शन वर्तते। अत्र वयं add फंक्शन कॉल कुर्मः। संकलनक्रिया भूत्वा फलितं मुद्राप्यते। अधुना सेव् नुदन्तु। अधुना प्रोग्राम इतीदं एक्सिक्यूट कुर्मः। कृपया Ctrl Alt तथा T कीलकानि युगपन् नुत्वा टर्मिनल उद्घाटयन्तु। कंपाइल कर्तुं GCC function.c-o fun इति टङ्कयन्तु। एक्सिक्यूट कर्तुं ./fun इति टङ्कयित्वा एंटर नुदन्तु। वयं sum of a and b is 5 इति फलितं पश्यामः। अधुना प्रोग्राम प्रति आगच्छन्तु। फंक्शन्स् इतीमानि पैरामीटर्स् अथवा आर्गुमेंट्स् इति विशिष्टानि आइडेंटिफायर्स् युतानि भवेयुः। अधुना तदेव उदाहरणम् आर्गुमेंट्स् इत्येतैः सह पश्यामः। अहं कानिचन परिवर्तनान्यत्र करोमि। int add int a, int b इति टङ्कयन्तु। वयमत्र एकं फंक्शन add डिक्लेयर कृतवन्तः। int a तथा int b इतीमे add फंक्शन इत्यस्य आर्गुमेंट्स् वर्तेते। इदं डिलीट कुर्मः। a तथा b इतीमे इनिशियलाइज करणं नावश्यकम्। printf स्टेटमेंट निष्कासयन्तु। int main इति टङ्कयन्तु। वयमत्र sum इति वेरिएबल डिक्लेयर कुर्मः। int sum सेमिकोलन् इति टङ्कयन्तु। पश्चात् sum इक्वल टु add 5,4 सेमिकोलन् इति टङ्कयन्तु। अत्र वयं add फंक्शन कॉल कुर्मः। पश्चात् वयं पैरामीटर्स् इतीमानि 5 तथा 4 इति पास कुर्मः। 5 इतीदं a मध्ये तथा 4 इतीदं b मध्ये स्टोर जायन्ते। संकलनक्रिया सम्भवति। अधुना फलितं मुद्रापयामः। अतः printf sum is %d/n sum इति टङ्कयामः। इदं डिलीट कुर्वन्तु, यतोहि वयम् उपरि फंक्शन कॉल कृतवन्तः। रिटर्न 0 सेमिकोलन् इति टङ्कयन्तु। एकं नॉन void फंक्शन रिटर्न स्टेटमेंट युतं भवेदेव, येन वैल्यू प्रत्यर्प्यते। सेव् नुदन्तु। अधुना प्रोग्राम इतीदं एक्सिक्यूट कुर्मः। टर्मिनल प्रति आगच्छन्तु। पूर्ववदेव कंपाइल कुर्वन्तु। अधुना एक्सिक्यूट कुर्वन्तु। फलितं sum is 9 इति प्रदर्शितम्।
अधुना इदमेव प्रोग्राम C++ मध्ये कथं एक्सिक्यूट करणीयमिति पश्यामः। अस्माकं प्रोग्राम प्रति आगच्छन्तु। अहमत्र कानिचन परिवर्तनानि करोमि। अतः Shift Ctrl तथा S कीलकानि युगपन् नुदन्तु। अधुना सञ्चिकां .cpp एक्सटेन्शन इत्यनेन सह सेव् कुर्वन्तु। सेव् नुदन्तु। आदौ वयं हेडर फाइल इतीदं IOStream इति परिवर्तयामः। वयमत्र यूसिंग स्टेटमेंट संयोजयामः। फंक्शन डिक्लेरेशन इतीदं C++ मध्ये समानं वर्तते। अतोऽत्र किमपि परिवर्तनं नावश्यकम्। अधुना printf स्टेटमेंट इत्यस्य स्थाने cout स्टेटमेंट उपयुञ्ज्महे। यतः वयं cout फंक्शन इतीदं C++ मध्ये लाइन मुद्रापयितुम् उपयुञ्ज्महे। अस्माकमत्र फॉर्मेट स्पेसिफायर तथा \n च नावश्यके। कोमा इतीदं डिलीट कुर्वन्तु। अधुना द्वे ओपनिंग एंगल ब्रैकेट्स टङ्कयन्तु। सम इत्यस्यानन्तरं पुनः द्वे एंगल ब्रैकेट्स टङ्कयन्तु। डबल कोट्स इत्यस्यानन्तरं \n टङ्कयन्तु। क्लोजिंग ब्रैकेट्स डिलीट कुर्वन्तु। अधुना सेव् नुदन्तु। अधुना प्रोग्राम इतीदं कंपाइल कुर्मः। टर्मिनल प्रति आगच्छन्तु। अत्र g फंक्शन .cpp -o fun1 इति टङ्कयन्तु। वयमत्र fun1 प्राप्तवन्तः यतोहि आउटपुट फाइल fun इतीदं ओवरराइट कर्तुं नेच्छामः। एंटर नुदामः। ./fun1 इति टङ्कयन्तु। आउटपुट sum is 9 इति प्रदर्शितम्। अधुना वयं जायमानान् सामान्यदोषान् पश्यामः। वयमत्र 4 इत्यस्य स्थाने x इति टङ्कयामः चेत् अन्यानि कोड्स् अहं तथैव स्थापयामि। सेव् नुदन्तु। अधुना कंपाइल कुर्मः। वयं लाइन नंबर 10 मध्ये एरर पश्यामः। x was not declared in this scope इति। यतोहि x इतीदं कैरेक्टर वेरिएबल वर्तते। इदं कुत्रापि डिक्लेयर न कृतम्। अपि च अस्माकं add फंक्शन इंटिजर वेरिएबल आर्गुमेंट रूपेण प्राप्तवदस्ति। अतः रिटर्न टाइप तथा रिटर्न वैल्यू अनयोर्मध्ये असमानता वर्तते। अधुना प्रोग्राम प्रति आगच्छन्तु। अधुना एरर फिक्स कुर्मः। लाइन नंबर 10 मध्ये 4 इति टङ्कयन्तु। सेव् नुदन्तु। अधुना पुनः एक्सिक्यूट कुर्मः। प्रॉम्प्ट इतीदं क्लियर कुर्मः। पूर्ववत् कंपाइल कुर्वन्तु। आम्, इदं कार्यं करोति। वयमधुना अन्यमेकं सामान्यदोषं पश्यामः। अत्र वयं एकमेव पैरामीटर पास कुर्मः चेत् 4 निष्कास्य सेव् नुदन्तु। टर्मिनल प्रति आगच्छन्तु। कंपाइल कुर्मः। लाइन नंबर 10 मध्ये दोषः दृश्यते। Too few arguments to function int add int, int इति। प्रोग्राम प्रति आगच्छन्तु। अत्र वयं द्वे पैरामीटर्स् प्राप्तवन्तः इति ज्ञायते। int a तथा int b च। अपि च अत्र वयं केवलं एकं पैरामीटर पास कुर्मः। अतः इदं एरर यच्छति। अधुना दोषपरिमार्जनं कुर्मः। 4 इति टङ्कयन्तु। सेव् नुदन्तु। टर्मिनल प्रति आगच्छन्तु। अधुना एक्सिक्यूट कुर्मः। आम्, इदं कार्यं करोति। स्लाइड्स् प्रति आगच्छन्तु। सारं पश्यामः। अस्मिन् पाठे वयं फंक्शन तथा फंक्शन इत्यस्य सिंटैक्स, आर्गुमेंट विना फंक्शन, तद्यथा void add, आर्गुमेंट्स् इत्यनेन सह फंक्शन, तद्यथा int add int a, int b च ज्ञातवन्तः। पाठनियोजनत्वेन एकस्याः संख्यायाः वर्गम् अन्वेष्टुम् एकं प्रोग्राम लिखन्तु। अधस्तन लिंक मध्यस्थं वीडियो पश्यन्तु। इदं स्पोकेन ट्यूटोरियल प्रोजेक्ट इत्यस्य विवरणं यच्छति। उत्तमं बैंडविड्थ नास्ति चेत् डाउनलोड कृत्वा पश्यन्तु। स्पोकेन ट्यूटोरियल प्रोजेक्ट गणः स्पोकेन ट्यूटोरियल उपयुज्य कार्यशालां चालयति। ऑनलाइन परीक्षायाम् उत्तीर्णेभ्यः प्रमाणपत्रं च यच्छति। अधिकविवरणार्थं contact@spoken-tutorial.org इत्यस्मै लिखन्तु। स्पोकेन ट्यूटोरियल प्रकल्पः टॉक टू ए टीचर प्रोजेक्ट इत्यस्य भागोऽस्ति। इदं राष्ट्रिय साक्षरता मिशन ICT MHRD भारतसर्वकारस्य अनुदानं प्राप्तवदस्ति। अधिकविवरणं spoken-tutorial.org/nmeict-intro इत्यत्रोपलभ्यते। पाठस्यास्य अनुवादकः प्रवाचकश्च श्री नवीन भट्टः उप्पिनपट्टणम्।
धन्यवादाः।